ओम श्री गणेशाय नमः। बोलिए श्री सत्यनारायण भगवान की जय। अथ प्रथमोऽध्यायः। एकदा मुनयः सर्वे सर्वलोकहिते रताः सुरम्ये नैमिषारण्ये गोष्ठीं चक्रुर्मनोरमाम्। तदन्तरे महातेजो व्यासशिष्यो महायशाः सूतः शिष्यगणैर्युक्तः समायातो हरिं स्मरन्। तमायान्तं समालोक्य सूतं शास्त्रार्थपारगम् मुनिं सर्वे समुतस्थुः शौनकाद्यास्तपोधनाः। सोऽपि तान् सहसा भक्त्या मुनीन् परमवैष्णवान् नमाम दण्डवद्भूमौ सर्वधर्मविदाम्बरः। वरासने महाबुद्धिस्तैस्तदा मुनिसत्तमैः उवास सतसो मध्ये सर्वैः शिष्यगणैर्वृतः। तत्रोपविष्टं तं सूतं शौनको मुनिसत्तमः बद्धाञ्जलिरिमां वाचं प्रपृच्छ विनयान्वितः। महर्षे सूत सर्वज्ञे कलिकाले समागते केनोपायेन भगवन् हरिभक्तिर्भवेन्द्राणां। कलौ सर्वे भविष्यन्ति पापकर्मपरायणाः वेदविद्याविहीनाश्च तेषां श्रेयः कथं भवेत्। कलावन्नगताः प्राणा लोकाः स्वल्पायुस्तथा निर्धनाश्च भविष्यन्ति नानापीडाप्रपीडिताः। प्रयाससाध्यं सुकृतं शास्त्रेषु प्रथितं द्विजः तस्मात् केऽपि करिष्यन्ति कलौ न सुकृतं जनाः। सुकृतेषु विनष्टेषु प्रवृत्ते पापकर्मणि स्वंसाः प्रलयं सर्वे गमिष्यन्ति दुराशयाः। स्वल्पश्रमैरल्पवित्तैरल्पकालैश्च सत्तम यथा भावेन महत्पुण्यं तथा कथय सूतनः। यस्योपदेशतः पुण्यं पापं वा कुरुते जनः सततभागी भावेन मर्त्य इति शास्त्रेषु निर्णयः। पुण्योपदेशो सतयः कैतवैश्च विवर्जितः अपापो न विरोधी च चत्वारः केशवोपमा। ज्ञानं सम्प्राप्य संसारे यः परेभ्यो न यच्छति ज्ञानरूपी हरिस्तस्मै प्रसन्न इव नेक्षते। ज्ञानरत्नैश्च युक्तो यः परसन्तोषकृन्नरः सत्ज्ञेयः समग्रेण नररूपधरो हरिः। व्रतेन तपसा किं वा प्राप्यते वाञ्छितं फलं तत्सर्वं श्रोतुमिच्छामि कथयस्व महामते। त्वमेव मुनिशार्दूल वेदवेदाङ्गपारगः त्वादृते न हि वक्तान्यो यतस्त्वं व्यासशिक्षितः। सूत उवाच धन्योऽसि त्वं मुनिश्रेष्ठ त्वमेव वैष्णवाग्रणीः यतः समस्तलोकानां हितमिच्छसि सर्वदा। शृणु शौनक वक्ष्यामि यत्त्वया श्रोतुमिष्यते नारदेनैव सम्प्रोक्तो भगवान् कमलापतिः। सुरर्षये यथैवाह तच्छृणुध्वं समाहिताः। स्वस्ति श्रीस्कन्दपुराणे रेवाखण्डे श्रीसत्यनारायणव्रतकथायां प्रथमोऽध्यायः। बोलिए श्री सत्यनारायण भगवान की जय। वृंदावन बिहारी लाल की जय।